नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। प्रधानमंत्री नरेंद्र मोदी ह्यः रात्रौ 8:30 राष्ट्रं सम्बोधितवान्। लोकसभया महिला आरक्षण सम्बद्धं संविधान संशोधन विधेयकं पारितं कर्तुं 2/3 बहुमतं न प्राप्तम्। एतदर्थम् एकदिवसानन्तरम् एतत् सम्बोधनम् अभवत्, यतः विपक्षीय दलानि अस्य समर्थनं न कृतवन्तः। परिसीमन प्रक्रियया सह संयुक्तं महिला आरक्षणस्य समुपस्थापितं विधानम् एतत् सुदीर्घ चर्चायै अनन्तरम् अपि स्वलक्ष्य प्राप्यत विफलं जातम्। संसदे लोकसभा राज्यसभा चौबे सदने अनिश्चितकालाय स्थगिते। अनेन सह अस्य वर्षस्य जनवरी मासस्य 28 दिनाङ्कात् आरब्धम् एतद् आयव्ययसत्रं समाप्तिं गतम्। लोकसभायां समापनाभिभाषणे अध्यक्षः ओम बिर्ला अवदत् यत् आयव्ययसत्रस्य कालखण्डे सदनस्य उत्पादकता 93% आसीत्। सहैव सदनस्य अधुना यावत् 31 उपवेशनानि जातानि। श्री बिर्ला वर्य अवदत् यत् सत्रस्य कालखण्डे 12 प्रशासनिक विधेयकाः प्रस्तुताः तथा च 9 विधेयकाः पारिताः अभवन्। एतेषु 26,2000 वित्त विधेयकः, 25,2000 वर्षस्य ऋणग्रस्तं संशोधन विधेयकः, 26,2000 आंध्रप्रदेश पुनर्घटनस्य संशोधन विधेयकः, 26,2000 जनविश्वास प्रावधान संशोधन विधेयकः, 26,2000 तथा केंद्रीय सशस्त्र आरक्षी बल विधेयकः च समाविष्टाः सन्ति। शून्यकाले सदस्यैः 26,100 संख्यकाः सार्वजनिक महत्वस्य विषयाः उपस्थापिताः। राज्यसभायां समापन अभिभाषणे अध्यक्षः सीपी राधाकृष्णन् उक्तवान् यत् सदनम् आहत्य 57,100 होरापर्यन्तं सञ्चालितम्। अस्य सत्रस्य उत्पादकता प्रायः 10,100% आसीत्। केंद्रीय मंत्रिमंडलेन भारत समुद्रीय बीमा कोशः इति नाम्ना एकस्य देशान्तर योगक्षेम कोशस्य निर्माणाय स्वीकृतिः प्रदत्ता। अस्य कृते 80,900,12,000 कोटि रूप्यकाणां सार्वभौम प्रत्याभूतिः अपि प्रदत्ता, येन निरन्तरं समुद्रीय बीमा सुविधा उपलभ्येत। मंत्रिमंडल सभायाः अनन्तरं नवदिल्ल्यां वार्ताहरैः सह वार्तालापावधौ सूचना प्रसारण मंत्री अश्विनी वैष्णवः उक्तवान् यत् एषः कोशः सुनिश्चितं करिष्यति यत् भारतीय व्यापाराय अन्ताराष्ट्रिय स्थानेभ्यः भारततः च बहिः गच्छतां पोतानां कृते सुलभा बीमा सुविधा प्राप्येत। असाधु समुद्रीय मार्गेषु गमनागमन समये अपि एषा सुविधा सुलभा भविष्यति। एषः निर्णयः अस्य वर्षस्य जनवरी मासस्य 1 दिनाङ्कतः प्रभावी भविष्यति। तमिलनाडु राज्ये प्रधानमंत्री वाजपेयी दलस्य वरिष्ठ नेता च नरेंद्र मोदी राष्ट्रिय जनतांत्रिक गठबंधनस्य अभ्यर्थिनां पक्षे मतदानार्थं कोयम्बत्तूर नगरे प्रचारम् अकरोत्। विमानपट्टनात् कार्यक्रमस्थलं प्रति कोडिशियां प्रति सः मार्गप्रदर्शनं माध्यमेन अकरोत्। अपरपक्षे डीएमके प्रमुख मुख्यमंत्री च एमके स्टालिन परिसीमन विधेयकम् आलक्ष्य भाजपेति दलस्य अथ च एआईएडीएमके इत्यस्य आलोचनां कुर्वन् अस्ति। कांग्रेस नेता राहुल गांधी पोन्नेरी क्षेत्रे प्रचारं कुर्वन् राज्येन सह स्वस्य आत्मीय सम्बन्धं स्मृतवान्। ग्रीष्मस्य आर्द्रतायाः प्रकोपे सत्यपि पश्चिमबंगे विधानसभा निर्वाचनार्थं राजनीतिक प्रचारः तीव्रतरः जातः। तृणमूल कांग्रेस प्रमुखः मुख्यमंत्री च ममता बनर्जी स्वदलस्य अभ्यर्थिनां समर्थनार्थं हावड़ा मंडले एकां जनसभाम् अकरोत्। तृणमूल नेता अभिषेक बनर्जी एकेन मार्गप्रदर्शनेन सह सम्मिलितः। सः पूर्ववर्धमानः मंडले अन्यासु जनसभासु अपि भागं गृहीष्यति इति संभावना वर्तते। महाराष्ट्रस्य अमरावती मंडले परातवाड़ा प्रकरणस्य
समीक्षार्थं राष्ट्रीय महिला आयोगस्य अध्यक्ष विजया राहटकर महोदया एकस्याम् उच्चस्तरीय समीक्षा सभायाम् अध्यक्षतां कृतवती। आयोगेन सम्बन्धितः अधिकारिणः आदिष्टाः यत् ते फोरेन्सिक विश्लेषणमिति न्यायिक वैज्ञानिक परीक्षणं त्वरितं कुर्वन्तु। सहैव प्रति 5 दिनेषु आयोगे प्रगति विवरणं प्रस्तवन्तु। विवरण प्रस्तुति समये ग्रामीण आरक्षकः अधीक्षकः विशालानन्दः न्यवेदयत् यत् मुख्य अभियुक्तेन सह अधुना यावत् 8 अभियुक्ताः निगृहीताः सन्ति इति वार्ताः। धन्यवादाः।